श्रीपार्वत्युवाच देवदेव महादेवा शङ्करप्राणवल्लभा कञ्च श्रोतुमिच्छामि बालया वद मे प्रभो। श्रीमहेश्वर उवाच श्रीबाला कवचं देवी महाप्राणाधिकं परं वक्ष्यामि सावधानात्वं शृणुष्वावहिता प्रिये। अस्य श्रीबालकवचस्तोत्रमहामन्त्रस्य श्रीदक्षिणामूर्तिऋषिः पङ्क्तिच्छन्दबाला त्रिपुरसुन्दरी देवता। ऐं बीजं सौः शक्तिः क्लीं कीलकं श्रीबाला त्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् अरुणकिरणजालैरञ्चिताशावकाश विधृतजपपठीक पुस्तकाभीतिहस्ता इतरकरवराढ्या पुल्लकल्हारसंस्था निवसतु हृदि बाला नित्यकल्याणशीला। ऐं वाग्भवः पातु शीर्षे क्लीं कामराजस्तदा हृदि। सौः शक्तिबीजं मां पातु नाभे गुह्ये च पादयोः। ऐं क्लीं सौः वदने पातु बाला मां सर्वसिद्धये। ह्रैं श्रीं ह्लीं सौं पातु स्कन्दे भैरवी कण्ठदेशतः। सुन्दरी नाभिदेशे व्याचर्चे कामकला सदा। भ्रूनासयोरन्तराळे महात्रिपुरसुन्दरी। ललाटे सुभगा पातु भगा मां कण्ठदेशतः। भगोदयातु हृदये उदरे भगसर्पिणी। भगमाला नाभिदेशे लिङ्गे पातु मनोभवा। गुह्ये पातु महावीरा राजराजेश्वरी शिवा। चैतन्यरूपिणी पातु पादयोर्जगदम्बिका। नारायणी सर्वगात्रे सर्वकार्यशुभङ्करी। ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा। पश्चिमे पातु वाराही ह्युत्तरे तु महेश्वरी। आग्नेयां पातु कौमारी महालक्ष्मीश्च नैऋते। वायव्ये पातु चामुण्डा चेन्द्राणी पातु केशके। जले पातु ममा माया पृथिव्यां सर्वमङ्गला। क्लीं मां सर्वतः पातु सकलः ह्रीं पातु सन्धिषु। बले स्थले तथाकाशे दिक्षु राजगृहे तथा। क्षूं क्षें मां त्वरिता पातु सक्लीं सक्लीं मनोवा। हंसपाया महादेवी परं निष्कलदेवता। विजयी मङ्गलादूती कल्याणी भगमालिनी। ज्वालामालिनी नित्या च सर्वदा पातु मां शिव। इत्येतकवचं देवी बाला देव्या प्रकीर्तितः। सर्वस्वं मे तव प्रीत्या प्राणवद्रक्षितं कुरु।
श्रीपार्वत्युवाच देवदेव महादेव शङ्करप्राणवल्लभा कञ्च श्रोतुमिच्छामि बालया वद मे प्रभो। श्रीमहेश्वर उवाच श्रीबाला कवचं देवी महाप्राणाधिकं परं वक्ष्यामि सावधानात्वं शृणुष्वावहिता प्रिये। अस्य श्रीबालकवचस्तोत्रमहामन्त्रस्य श्रीदक्षिणामूर्तिऋषिः पङ्क्तिच्छन्दबाला त्रिपुरसुन्दरी देवता। ऐं बीजं सौः शक्तिः क्लीं कीलकं श्रीबाला त्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् अरुणकिरणजालै रञ्चिताशावकाश विधृतजपपठीक पुस्तकाभीतिहस्ता इतरकरवराढ्या पुल्लकल्हारसंस्था निवसतु हृदि बाला नित्यकल्याणशीला। ऐं वाग्भवः पातु शीर्षे क्लीं कामराजस्तदा हृदि सौः शक्तिबीजं मां पातु नाभे गुह्ये च पादयोः। ऐं क्लीं सौः वदने पातु बाला मां सर्वसिद्धये। ह्रैं श्रीं ह्लीं सौं पातु स्कन्दे भैरवी कण्ठदेशतः। सुन्दरी नाभिदेशे व्याचर्चे कामकला सदा भ्रूनासयोरन्तराळे महात्रिपुरसुन्दरी। ललाटे सुभगा पातु भगा मां कण्ठदेशतः। भगोदयातु हृदये उदरे भगसर्पिणी। भगमाला नाभिदेशे लिङ्गे पातु मनोभवा। गुह्ये पातु महावीरा राजराजेश्वरी शिवा। चैतन्यरूपिणी पातु पादयोर्जगदम्बिका। नारायणी सर्वगात्रे सर्वकार्यशुभङ्करी। ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा। पश्चिमे पातु वाराही ह्युत्तरे तु महेश्वरी। आग्नेयां पातु कौमारी महालक्ष्मीश्च नैऋते। वायव्ये पातु चामुण्डा चेन्द्राणी पातु केशके। जले पातु ममा माया पृथिव्यां सर्वमङ्गला। क्लीं मां सर्वतः पातु सकलः ह्रीं पातु सन्धिषु। बले स्थले तथाकाशे दिक्षु राजगृहे तथा। क्षूं क्षें मां त्वरिता पातु सह्लीं सक्लीं मनोवा। हंसपाया महादेवी परं निष्कळदेवता। विजयी मङ्गलादूती कल्याणी भगमालिनी। ज्वालामालिनी नित्या च सर्वदा पातु मां शिव। इत्येतकवचं देवी बाला देव्या प्रकीर्तितः। सर्वस्वं मे तव प्रीत्या प्राणवद्रक्षितं कुरु।
श्रीपार्वत्युवाच देवदेव महादेवा शङ्करप्राणवल्लभा कञ्च श्रोतुमिच्छामि बालया वद मे प्रभो। श्रीमहेश्वर उवाच श्रीबाला कवचं देवी महाप्राणाधिकं परं वक्ष्यामि सावधानात्वं शृणुष्वावहिता प्रिये। अस्य श्रीबालकवचस्तोत्रमहामन्त्रस्य श्रीदक्षिणामूर्तिऋषिः पङ्क्तिच्छन्दबाला त्रिपुरसुन्दरी देवता। ऐं बीजं सौः शक्तिः क्लीं कीलकं श्रीबाला त्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् अरुणकिरणजालै रञ्चिताशावकाश विधृतजपपठीक पुस्तकाभीतिहस्ता इतरकरवराढ्या पुल्लकल्हारसंस्था निवसतु हृदि बाला नित्यकल्याणशीला। ऐं वाग्भवः पातु शीर्षे क्लीं कामराजस्तदा हृदि। सौः शक्तिबीजं मां पातु नाभे गुह्ये च पादयोः। ऐं क्लीं सौः वदने पातु बाला मां सर्वसिद्धये। ह्रैं श्रीं ह्लीं सौं पातु स्कन्दे भैरवी कण्ठदेशतः। सुन्दरी नाभिदेशे व्याचर्चे कामकला सदा। भ्रूनासयोरन्तराळे महात्रिपुरसुन्दरी। ललाटे सुभगा पातु भगा मां कण्ठदेशतः। भगोदयातु हृदये उदरे भगसर्पिणी। भगमाला नाभिदेशे लिङ्गे पातु मनोभवा। गुह्ये पातु महावीरा राजराजेश्वरी शिवा। चैतन्यरूपिणी पातु पादयोर्जगदम्बिका। नारायणी सर्वगात्रे सर्वकार्यशुभङ्करी। ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा। पश्चिमे पातु वाराही ह्युत्तरे तु महेश्वरी। आग्नेयां पातु कौमारी महालक्ष्मीश्च नैऋते। वायव्ये पातु चामुण्डा चेन्द्राणी पातु केशके। जले पातु ममा माया पृथिव्यां सर्वमङ्गला। क्लीं मां सर्वतः पातु सकलः ह्रीं पातु सन्धिषु। बले स्थले तथाकाशे दिक्षु राजगृहे तथा। क्षूं क्षें मां त्वरिता पातु सक्लीं सक्लीं मनोवा। हंसपाया महादेवी परं निष्कळदेवता। विजयी मङ्गलादूती कल्याणी भगमालिनी। ज्वालामालिनी नित्या च सर्वदा पातु मां शिव। इत्येतकवचं देवी बाला देव्या प्रकीर्तितः। सर्वस्वं मे तव प्रीत्या प्राणवद्रक्षितं कुरु।
श्रीपार्वत्युवाच देवदेव महादेवा शङ्करप्राणवल्लभा कञ्च श्रोतुमिच्छामि बालया वद मे प्रभो। श्रीमहेश्वर उवाच श्रीबाला कवचं देवी महाप्राणाधिकं परं वक्ष्यामि सावधानात्वं शृणुष्वावहिता प्रिये। अस्य श्रीबालकवचस्तोत्रमहामन्त्रस्य श्रीदक्षिणामूर्तिऋषिः पङ्क्तिच्छन्दबाला त्रिपुरसुन्दरी देवता। ऐं बीजं सौः शक्तिः क्लीं कीलकं श्रीबाला त्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् अरुणकिरणजालै रञ्चिताशावकाश विधृतजपपठीक पुस्तकाभीतिहस्ता इतरकरवराढ्या पुल्लकल्हारसंस्था निवसतु हृदि बाला नित्यकल्याणशीला। ऐं वाग्भवः पातु शीर्षे क्लीं कामराजस्तदा हृदि। सौः शक्तिबीजं मां पातु नाभे गुह्ये च पादयोः। ऐं क्लीं सौः वदने पातु बाला मां सर्वसिद्धये। ह्रैं श्रीं ह्लीं सौं पातु स्कन्दे भैरवी कण्ठदेशतः। सुन्दरी नाभिदेशे व्याचर्चे कामकला सदा भ्रूनासयोरन्तराळे महात्रिपुरसुन्दरी। ललाटे सुभगा पातु भगा मां कण्ठदेशतः। भगोदयातु हृदये उदरे भगसर्पिणी। भगमाला नाभिदेशे लिङ्गे पातु मनोभवा। गुह्ये पातु महावीरा राजराजेश्वरी शिवा। चैतन्यरूपिणी पातु पादयोर्जगदम्बिका। नारायणी सर्वगात्रे सर्वकार्यशुभङ्करी। ब्रह्माणी पातु मां पूर्वे दक्षिणे वैष्णवी तथा। पश्चिमे पातु वाराही ह्युत्तरे तु महेश्वरी। आग्नेयां पातु कौमारी महालक्ष्मीश्च नैऋते। वायव्ये पातु चामुण्डा चेन्द्राणी पातु केशके। जले पातु ममा माया पृथिव्यां सर्वमङ्गला। क्लीं मां सर्वतः पातु सकलः ह्रीं पातु सन्धिषु। बले स्थले तथाकाशे दिक्षु राजगृहे तथा। क्षूं क्षें मां त्वरिता पातु सक्लीं सक्लीं मनोवा। हंसपाया महादेवी परं निष्कलदेवता। विजयी मङ्गलादूती कल्याणी भगमालिनी। ज्वालामालिनी नित्या च सर्वदा पातु मां शिव। इत्येतकवचं देवी बाला देव्या प्रकीर्तितः। सर्वस्वं मे तव प्रीत्या प्राणवद्रक्षितं कुरु।
त्रिपुर सुंदरि गई कोनु महारती गानलोल जालमेला दारि चूपुमा बाला त्रिपुर सुंदरि गई कोनु महारती गानलोल जालमेला दारि चूपुमा సుందరాంగి అందరు నీ సాటిరారుగా సందేహమును అందముగా తీర్పుమంటిమి సుందరాంగి అందరు నీ సాటిరారుగా సందేహమును అందముగా తీర్పుమంటిమి బాలా త్రిపుర సుందరి గై కొను మహారతి గానలోల జాలమెలా దారి చూపుమా వాసికెక్కియున్న దానవనుచు నమ్మితి రాసిగ సిరి సంపదలిచ్చి బ్రోవుమంటిని వాసికెక్కియున్న దానవనుచు నమ్మితి రాసిగ సిరి సంపదలిచ్చి బ్రోవుమంటిని బాలా త్రిపుర సుందరి గై కొను మహారతి గానలోల జాలమెలా దారి చూపుమా ఓం క్లీం శ్రీం యనుచు మదిని తలచుచుంటిమి ఆపదలెడ బాపవమ్మ అతివ సుందరి ఓం క్లీం శ్రీం యనుచు మదిని తలచుచుంటిమి ఆపదలెడ బాపవమ్మ అతివ సుందరి బాలా త్రిపుర సుందరి గై కొను మహారతి